सर्वमंगल्य मांगल्य शिवे सर्वार्थ साधिके शरण्य त्र्यंबके गौरी नारायणी नमोस्तुते. श्री सूक्त. हरि ओम. हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चंद्रा हिरण्यमयीं लक्ष्मी जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्या हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे शिर्मा देवी जुषतां कासोस्मितां हिरण्यप्राकारा आर्धा ज्वलन्ती तृप्तां तर्पयन्तीं पद्मस्थितां पद्मवर्णां तामिहोपवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्ती श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णो तपसोऽधिजातो वनस्पतिहास्तव वृक्षोस्तव बिल्लवाः तस्य फलानि तपसा नुन्दतु मायान्तरायाश्च बाह्यालक्ष्मी उपेतु मा देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिसमृद्धिं ददातु मे श्रुतिपाशामलां ज्येष्ठा अलक्ष्मीं नाश्यामहम् अभूतिं समृद्धि च सर्वा निर्नुदे मे गृहात् गन्धद्वारा दुराधर्षा नित्यपुष्टां करिषिणीम् ईश्वरी सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकृति वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रयता यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दम श्रियं वासमे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितमेक्वसमे गृहे नीचदेवी मातरं श्रियं वासमे कुले आद्रायाः करिणी यष्टि स्वर्णा हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मी जातवेदो महावः आद्रा पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रा हिरण्यमयीं लक्ष्मी जातवेदो महावः ताम आवह जातवेदो लक्ष्मी मनपगामिनीं यस्या हिरण्यं प्रभुतं गावो दाशोश्वान् विन्देयं पुरुषाणः यः शुचि प्रयतो भूत्वा जुहुयादज्वमन्वहं सुक्तं पञ्चं दशरथ च श्रीकामं सन्ततं जपेत पद्मानने पद्मऊरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यलभाम्यहम् अश्वदाये गोदाये धनदाये महाधने धनमे लभतां देवी सर्वकामाश्चं देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलादाक्षे विश्वप्रिये विश्वमनोकुले तत्त्वपाद पद्ममयि सन्धिस्तव पुत्रपौत्रं धनं धान्यं हस्तश्वादिग्वये रथं प्रजानां भवसि माता आयुष्यमन्तं करोतु मे धनम् अग्ने धनं वायुं धनं सूर्यं धनं वसुः धनम् इन्द्रो बृहस्पतिं वरुणं धनम् अस्तु मे वेनतये सोमं पिबं सोमं पिबतु ऋतः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनाः न क्रोधो च न मात्सर्य न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत सरसिजनिलये सरोजहस्ते धवलतराङ्कुशगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यं विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियां लक्ष्मीप्रियसखी देवी नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमदातु मा विधातु शोभमानमहिमते धान्यं धनं पशु बहुपुत्रलाभं शतसंवत्सरं दीर्घामायु इति श्रीसूक्तम्.